सत्यं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कलमिदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच मे सत्यं वच मे अवत्वं माम् अवसोतारम् अवदातारम् अवदातारम् अनमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवचोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वामानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारितो नित्यं त्वं शक्तित्रयात्मिकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरों गणादि पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारा परधरा अरधेन्दुलसितां तारेण रुद्धम् एतत्त्वमनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारा शान्तरूपम् बिन्दुत्तररूपम् नादासन्धानं संगीता सन्धि सहिता गणेशविद्या गणकर्षि निश्चित गायत्री छन्दा श्रीमहागणपति देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरहस्तं पाशमङ्कुशधारणम् अभयं च वरदं वस्तै बिभ्राणां मूषकध्वजं रक्तं लम्बोदरं शूल्पकणकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः पूजितं भक्तानुकम्पिनं देवं जगत्कारणमुत्थितम् आदिभूतं च सृष्ट्यादौ प्रगतेत् पुरुषात्परम् एवं ध्यायति यो नित्यं सा योगी योगिनः परा नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ गणपतये नमः।